हरये नमः। तैकसप्ततमोऽध्यायः। श्रीशुक उवाच इति उदीरितम् आकर्ण्य देवर्षेः उद्धवः अब्रवीत् सभ्यानां मतम् आज्ञाय कृष्णस्य च महामतिः। उद्धव उवाच यदुक्तं ऋषिणा देव साचिव्यं यक्ष्यतः त्वया कार्यं पैतृष्वसेयस्य रक्षा च शरण ऐषिणां यष्टव्यं राजसूयेन दिक्चक्रजयिना विभो। अतः जरासुत जयः उभय अर्थः मतो मम अस्माकं च महानर्थः हि एतेन एव भविष्यति। यशश्च तव गोविन्द राज्ञः बद्धान् विमुञ्चतः स वै दुर्विषहः राजा नाग ऐतसमो बले बलानामापि च अन्येषां भीमं समबलं विना द्वैरते स तु जेतव्यः मा शत अक्षौहिणीयुतः ब्रह्मण्यः अभ्यर्थितः विप्रैः न प्रत्याख्याति कर्हिचित् ब्रह्मवेषधरो गत्वा तं विच्छेद वृकोदरः हनिष्यति न सन्देहः द्वैरते तव सन्निधौ। निमित्तं परम ईशस्य विश्वसर्गनिरोधयोः हिरण्यगर्भः शर्वश्च कालस्य अरूपिणः तव गायन्ति ते विशदकर्मगृहेषु देव्यः राज्ञां शत्रुवधम् आत्मविमोक्षणं च गोप्यश्च कुञ्जरपतेः जनकात्मजायाः पित्रोश्च लब्धशरणाः मुनयः वयं च। जरासन्धवधः कृष्ण भूरि अर्थाय उपकल्पते प्रायः पाकविपाकेन तव च अभिमतः क्रतुः। श्रीशुक उवाच इति उद्धववचः राजन् सर्वतो भद्रमच्युतं देवर्षिः यद् वृद्धाश्च कृष्णश्च प्रत्यपूजयन् अथ आदिशत् प्रयाणाय भगवान् देवकीसतः भृत्यान् दारुकजैत्रादीन् अनुज्ञाप्य गुरून् विभुः निर्गमय्य अवरोधान् स्वान् स सुतान् स परिच्छदान् संकर्षणम् अनुज्ञाप्य यदुराजं च शत्रुघ्न सूत उपनीतं स्वरथम् आरुहत् गरुडध्वजं ततो रथद्विपभटसादिनायकैः करालया परिवृत आत्मसेनया मृदङ्गभेर्यानकशङ्खगोमुखैः प्रघोषघोषितककुभः निराक्रमत् नृवाजिका काञ्चन शिविकाभिः अच्युतं सह आत्मजाः पतिम् अनुसुव्रताययुः वर अम्बर आभरणविलेपनस्रजः सुसंवृताः नृभिः असि चर्मपाणिभिः नर उष्ट्र गोमहिष कर अश्वतरी अनः करेणुभिः परिजनवारयोषितः सुअलङ्कृताः कटकुटी कम्बल अम्बराधि उपस्कराः ययुः अधियुज्य सर्वतः फलं बृहध्वजपटछत्रचामरैः वर आयुध आभरणकिरीटवर्मभिः दिवांशुभिः तुमुलरवं बभौरवेः यथा अर्णवः क्षुभिततिमिङ्गिल ऊर्मिभिः अतः मुनिः यदुपदिना सभाजितः प्रणम्य तं हृदि विदधत् विहाय सा निशम्य तद्व्यवसितम् आहृत अर्हणः मुकुन्द सन्दर्शन निर्वृत इन्द्रियः। राजदूतम् उवाच इदं भगवान् प्रीणयन् गिरा मा वैष्ठदूत भद्रं वः घातयिष्यामि मागधम् इत्युक्तः प्रस्थितः दूतः यथावत् अवदत् नृपान् ते अपि सन्दर्शनं शौरेः प्रत्यैच्छन् यन्मुमुक्षवः आनर्त सव्वीर मरून् तीर्त्वा विनशनं हरिः गिरिनदीः अतीयाय पुरग्राम व्रजाकरान् ततो दृशद्वतीं तीर्त्वा मुकुन्दो अथ सरस्वतीं पाञ्चालानत मत्स्यांश्च शक्रप्रस्थम् अथागमत् तम् उभागतम् आकर्ण्य प्रीतः दुर्दर्शनं नृणाम् अजातशत्रुः निरगात् स उपाध्यायः सुहृद्व्रतः गीतवादित्रघोषेण ब्रह्मघोषेण भूयसा अभ्ययात् स हृषीकेशं प्राणाः प्राणमिव आदृतः दृष्ट्वा विक्लिन्नहृदयः कृष्णं स्नेहेन पाण्डवः चिराद् दृष्टं प्रियतमं सस्वजे अथ पुनः
दोर्भ्यां परिष्वज्य रमा अमलालयं मुकुन्दगात्रं नृपतिः हत अशुभः देवे परां निर्वृतिम् अश्रुलोचनः हृष्यत्तनुः विस्मृत लोकविभ्रमः तं मातुलेयं परिरभ्य निर्वृतः भीमः स्वयं प्रेमजव आकुल इन्द्रियः यमो किरीटी च सुहृत्तमं मुदा प्रवृद्धबाष्पाः परिरेभिरे अच्युतम् अर्जुनेन परिष्वक्तः यमाभ्याम् अभिवादितः ब्राह्मणेभ्यो नमस्कृत्य वृद्धेभ्यश्च यथार्हतः मानितः मानयामास कुरून् सृञ्जय कैकयान् सूतमागधगन्धर्वाः वन्दिनश्च उपमन्त्रिणः मृदङ्ग शङ्ख पट वीणा फणव गोमुखैः ब्राह्मणाश्च अरविन्दाक्षं तुष्टुभुः ननृतुः जगुः एवं सुहृद्भिः पर्यस्तः पुण्यश्लोकः शिखामणिः संस्तूयमानः भगवान् विवेश अलङ्कृतं पुरं संसिक्तवर्त्म करिणां मदगन्धतोयैः चित्रध्वजैः कनकतोरणपूर्णकुम्भैः मृष्टात्मभिः नवदुकूलविभूषणस्रक् गन्धैः नृभिः युवतिभिश्च विराजमानम् उदीप्तदीपबलिभिः प्रतिसद्मजाल निर्यातधूपरुचिरं विलसत्पताकं मूर्धन्यहेमकलशैः रजत उरुशृङ्गैः जुष्टं ददश्च भवनैः कुरु राजधाम प्राप्तं निशम्य नरलोचनपानपात्रम् औत्सुक्य विश्लतित केशदुकूलबन्धाः सद्यः विसृज्य गृहकर्मपतिंश्च तल्पे द्रष्टुं ययुः युवतयः स्म नरेन्द्रमार्गे तस्मिन् सुसङ्कुल इव अश्वरथद्विपद्भिः कृष्णं सभार्यम् उपलभ्य गृह अधिरूढाः नार्यः विकीर्य कुसुमैः मनसा उपगुह्य सुस्वागतं विदधुः उत्स्मयवीक्षितेन ऊचुः स्त्रियः पतिनिरीक्ष्य मुकुन्दपत्नीः तारायता उडुपसखाः किम् अकार्य अमोभिः चक्षुश्च यच्चक्षुषा पुरुषमौलिः उदारहास लीलावलोककलया उत्सवम् आतनोति तत्र उपसंगम्य पौराः मङ्गलपाणयः चक्रुः सपर्यां कृष्णाय श्रेणीमुख्याः हतयेन सह अन्तःपुरजनैः प्रीत्या मुकुन्दः पुल्ललोचनैः स सम्भ्रमैः अभ्युपेतः प्राविशद् राजमन्दिरं वृथा विलोक्य भ्रात्रेयं कृष्णं त्रिभुवनेश्वरं प्रीतात्मा उत्थाय पर्यङ्कात् स स्नुषा परिशस्वजे गोविन्दं गृहमानीय देवदेवेशमादृतः पूजायां न अविदत् कृत्यं प्रेम प्रमाद उपहतः नृपः पितृश्वसुः गुरुस्त्रीणां कृष्णः चक्रे अभिवादनं स्वयं च कृष्णाय राजन् भगिन्या च अभिवन्दितः श्वश्रवा संचोदिता कृष्णपत्नीश्च सर्वशः आनर्च रुक्मिणीं सत्यां भद्रां जाम्बवतीं तथा कालिन्दीं मित्राविन्दां च शैव्यां नाग्नजितीं सतीम् अन्याश्च अभ्यागतायाः तु वासः स्रग्मण्डनादिभिः सुखं निवासयामास धर्मराजः जनार्दनं स सैन्यं स अनुग अमात्यं स भार्यं च नवं तर्पयित्वा काण्डवेन वह्निं फाल्गुनसंयुतः मोचयित्वा मयं येन राज्ञे दिव्या सभा उवास कतिचित् मासान् राज्ञः प्रियचिकीर्षया विहरन् रथमारुह्य फल्गुनेन भटैः वृतः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णस्य इन्द्रप्रस्थगमनं नाम 1सप्ततितमोऽध्यायः। श्रीहरये नमः। अथ 2सप्ततितमोऽध्यायः। श्रीशुकोवाच एकदातु सभामध्ये आस्थितः मुनिभिः वृतः ब्राह्मणैः क्षत्रियैः वैश्यैः भ्रातृभिश्च युधिष्ठिरः आचार्यैः कुलवृद्धैश्च ज्ञातिसम्बन्धि बान्धवैः शृण्वतामेव च एतेषाम् आभाष्य इद उवाचः। युधिष्ठिर उवाच क्रतुराजेन गोविन्द राजसूयेन पावनीः यक्ष्ये विभूतिः भवतः तत् सम्पादय नः प्रभो। त्वत्पादुके अविरतं परिये चरन्ति ध्यायन्ति अभद्रनशने शुचयः गृह्णन्ति विन्दन्ति ते कमलनाभ भव अपवर्गम् आशासते यदि ते आशिष ईशन अन्ये तद्देवदेव भवतः चरणारविन्द सेवा अनुभावम् इह पश्यन्तु लोकयेशः ये त्वां भजन्ति न भजन्ति उत वा उभयेषां निष्ठां प्रदर्शय विभो कुरु सृञ्जयानां ब्रह्मण
मनः स्वपरभेदमतिः तव स्यात् सर्वात्मनः समदृशः स्वसुखानुभूतेः संसेवतां सुरतरोः इव ते प्रसादः सेवानुरूपम् उदयः न विपर्ययः अत्र। श्री भगवान् उवाच सम्यक् व्यवसितं राजन् भवता शत्रुकर्षण कल्याणी येन ते कीर्तिः लोकान् अनुभविष्यति ऋषीणां पितृदेवानां सुहृदामपि नः प्रभो सर्वेषामपि भूतानां ईप्सितः क्रतुराडयं विजित्य नृपतीन् सर्वान् कृत्वा च जगतीं वशे संवृत्य सर्वसंभारान् आहरस्व महाक्रतुं ये ते भ्रातरः राजन् लोकपालान् अंशसम्भवाः जितः अस्मि आत्मवता ते अहं दुर्जयः यो अकृतात्मभिः न कश्चित् मत्परं लोके तेजसा यशसा श्रिया विभूतिभिः वा अभिभवेत् देवः अपि किमु पार्थिवः। श्रीशुकोवाच निशम्य भगवद्गीतं प्रीतः पुल्लमुखाम्बुजः भ्रातॄन् दिग्विजये अयुङ्क्त विष्णुतेज उपब्रह्मितान् सह देवं दक्षिणस्याम् आदिशत् सह सृञ्जयैः दिशि प्रतीचां नकुलम् उदीच्यां सव्यसाचिनं प्राच्यां वृकोदरं मत्स्यैः केकयैः सह मद्रकैः ते विजित्य नृपान् वीराः आजगृः दिग्भ्यः ओजसा अजातशत्रवे भूरि द्रविणं नृप यक्ष्यते श्रुत्वा अजितं जरासन्दं नृपतेः ध्यायतः हरिः आह उपायं तमेव आद्यः उद्धवः यम् उवाचः भीमसेनः अर्जुनः कृष्णः ब्रह्मलिङ्गधराः त्रयः जग्मुः गिरिव्रजं तात बृहद्रथ सुतः यतः ते गत्वा अतिथ्यवेलायां गृहेषु गृहमेदिनं ब्रह्मण्यं सम् अयाचेरन् राजन्याः ब्रह्मलिङ्गिनः राजन् विद्धि अतिथीन् प्राप्तान् अर्तिनः दूरमागतान् तन्नः प्रयच्छ भद्रं ते यद्वयं कामयामहे किं दुर्मर्षं तितिक्षूणां किम् अकार्यम् असाधुभिः किं न देयं वदान्यानां कः परः समदर्शिनां यो अनित्येन शरीरेण सतां गेयं यशः ध्रुवं न आचिनोति स्वयं कल्पः स वाच्यः शोच्य एव सः हरिश्चन्द्रः रन्तिदेवः उञ्चवृत्तिः शिबिः बलिः व्याधः कपोतः बहवः हि अध्रुवेण ध्रुवं गताः। श्रीशुकोवाच स्वैरैः आकृतिभिः तांस्तो प्रकोष्ठैः जागतैः अपि राजन्यबन्धून् विज्ञाय दृष्टपूर्वान् अचिन्तयत् राजन्यबन्धवः हि एते ब्रह्मलिङ्गानि बिभ्रति ददामि भिक्षितं तेभ्यः आत्मानम् अपि दुश्चजं बलेः नु श्रूयते कीर्तिः वितता दिक्षु अकल्मषा ऐश्वर्यात् भ्रंशितस्यापि विप्रव्याजेन विष्णुना श्रियं जिगीषत इन्द्रस्य विष्णवे द्विजरूपिणे जानन्नपि महीं प्रादात् वार्यमाणो अपि दैत्यराट् जीवता ब्राह्मणार्थाय को नु अर्थः छत्रबन्धुना देहेन पतमानेन न ईकता विपुलं यशः इति उदारमतिः प्राह कृष्ण अर्जुन वृकोदरान् हे विप्राः व्रियतां कामः ददामि आत्मशिरः अपि भावः। श्रीभगवानुवाच युद्धं नः देहि राजेन्द्र द्वन्द्वशः यदि मन्यसे युद्धार्थिनः वयं प्राप्ताः राजन्याः न अन्नकाङ्क्षिणः असौ वृकोदरः पार्थः तस्य भ्राता अर्जुनः हि अयम् अनयोः मातुलेयं मां कृष्णं जानीहि ते रूपम् एवमावेदितः राजा जहास उच्चैः स्म मागधः आह च अमर्षितः मन्दाः युद्धं तर्हि ददामि वः न त्वया भीरुणा योत्स्ये युधि विक्लवचेतसा मथुरां स्वपुरीं त्यक्त्वा समुद्रं शरणं गतः अयं तु वयसा तुल्यः न अतिसत्त्वः न मे समः अर्जुनः न भवेत् योद्धा भीमः तुल्यबलो मम इत्युक्त्वा भीमसेनाय प्रादाय महतीं गदां द्वितीयां स्वयमादाय निर्जगाम पुराद्बहिः ततः समे कले वीरौ संयुक्तौ इतरेतरौ जग्रतुः व्रजकल्पाभ्यां गदाभ्यां रणदुर्मदौ मण्डलानि विचित्राणि सव्यं दक्षिणमेव च चरतः शुशुभे युद्धं नटयोः इव रङ्गिणः ततश्चटचटा शब्दः वज्रनिष्पेषसन्निभः गदयोः क्षिप्तयोः राजन् दन्तयोः इव दन्तिनोः ते वै गदे भुजजवेन निपात्यमाने अन्योन्यतः अंसकटिपादकर ऊरुजत्रून् चूर्णी बभूवतुः उपेत्य यथा अर्कशाखे संयुध्यतोः द्विरदयोः इव दीप्तमन्यवः इत्थं तयोः प्रहतयोः गदयोः
नृवीरौ क्रुद्धौ स्वमुष्टिभिः अयस्पर्शैः अपिष्टां शब्दस्तयोः प्रहरतोः इवयोः इव आसीत् निर्गातवज्रपरुषः तडताडनोत्तः तयोः एवं प्रकृतोः बल ओजसोः निर्विशेषम् अभूत् युद्धम् अक्षीण जवयोः नृप एवं तयोः महाराज युध्यतोः 27 दिनानि निरगंस्तत्र सुहृद्वत् निशि तिष्ठतोः एकदा मातुलेयं वै प्राह राजनृकोदरः न शक्तोऽहं जरासन्दं निर्जेतुं युधि माधव शत्रोः जन्मामृति विद्वान् जीवितं च जराकृतं पार्थम् आप्याययन् स्वेन तेजसा अचिन्तयत् हरिः संचिन्त्य अरिबद उपायं भीमस्य अमोघदर्शनः दर्शयामास विटपं पाठयन्निव सज्ञया तद्विज्ञाय महासत्वः भीमः प्रकृताम्बरः गृहीत्वा पादयोः शत्रुं पातयामास भूतले एकं पादं पदा आक्रम्य दोर्भ्याम् अन्यं प्रगृह्य सः गुदतः पाटयामास शाखामिव महागजः एकपाद ऊरु वृषण कटिपुष्ट स्तन अंसके एकबाहु अक्षि भ्रू कर्णे शकले ददृशुः प्रजाः हाहाकारः महानासीत् निगते मागधेश्वरे पूजयामास तु भीमं परिरभ्य जय अच्युतौ सहदेवं तत्तनयं भगवान् भूतभावनः अभ्यषिञ्चत अमेयात्मा मगधानां पतिं प्रभुः मोचयामास राजन्यान् समृद्धाः मागधेन ये इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे जरासन्धवधो नाम 270तमोऽध्यायः। श्रीहरये नमः। अथ 370तमोऽध्यायः। श्रीशुकोवाच अयि द्वे शतानि अष्टौ लीलया युधि निर्जिताः ते निर्गताः गिरिद्रोण्यां मलिनाः मलवाससः क्षुक्षामाः शुष्कवदनाः संरोध परिकर्षिताः ददृशुस्ते घनश्यामं पीतकौशेयवाससं श्रीवत्साङ्कं चतुर्बाहुं पद्मगर्भ अरुणेक्षणं चारुप्रसन्नवदनं स्फुरन् मकरकुण्डलं पद्महस्तं गदा शङ्कररताङ्गैः उपलक्षितं किरीटहार कटक कटिसूत्र अङ्गदाचितं वरमणिग्रीवं निवीतं वनमालया पिबन्त इव चक्षुर्भ्यां लिखन्त इव जिह्वया जिघ्रन्त इव नासाभ्यां रम्भन्त इव बाहुभिः प्रणेमुः हतपाप्मानः मूर्धभिः पादयोः हरेः कृष्ण सन्दर्शन आह्लाद ध्वस्त संरोदनक्लमाः प्रशंसुः हृषीकेशं गीर्भिः प्राञ्जलयः नृपाः राजान ऊचुः नमस्ते देवदेवेश प्रपन्न आर्तिहर अव्यय प्रपन्नान् पाहि नः कृष्ण निर्विण्णान् घोरसंस्कृतेः न येनं नाथ अनु असूयामः मागधं मधुसूदन अनुग्रहः यद्भवतः राज्ञां राज्यच्युतिः विभो राज्य ऐश्वर्य मद उन्नतः न श्रेयः विन्दते नृपः त्वन्मायया ईहितः अनित्याः मन्यते सम्पदः अचलाः मृगतृष्णां यथा बालाः मन्यन्ते उदकाशयम् एवं वैकारिके मायाम् अयुक्ताः वस्तु चक्षते वयं पुरा श्रीमदनष्टदृष्टयः जिगीषया अस्याः इतरेतरस्पृदः घ्नन्तक प्रजाः स्वाहा अतिनिर्घृणाः प्रभो मृत्युं पुरः त्वाम् अविगणय्य दुर्मदाः ते एव कृष्ण अद्य गम्भीररंहसा दुरन्तवीर्येण विचालिताः श्रियः कालेन तन्वा भवतः अनुकम्पया विनष्टदर्पाः चरणौ स्मरामते अतो न राज्यं मृगतृष्णरूपितं देहेन शश्वत्पतता रुजाम्बुवा उपासितव्यं स्पृहयामहे विभो क्रियाफलं प्रेत्य च कर्णरोचनं तं नः सम् आदिश उपायं येन ते चरण अम्बुजयोः स्मृतिः यथा न विरमेत अपि संस्तरताम् इह कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुकोवाच
संस्तूयमानः भगवान् राजभिः मुक्तबन्धनैः तानाः करुणः तात शरण्यः श्लष्णया गिरा। श्रीभगवानुवाच अद्य प्रभृति वः भूपाः मयि आत्मनि अखिलेश्वरे सुदृढा जायते भक्तिः बाढम् आशंसितं तथा दिष्ट्या व्यवसितं भूपाः भवन्तः ऋतभाषिणः श्रिया ऐश्वर्यमद उन्नाहं पश्य उन्मादकं नृणां हैहयः नहुषः वेनः रावणः नरकः अपरे श्रीमदात् भ्रंशिताः स्थानात् देव दैत्य नरेश्वराः भवन्तः एतद्विज्ञाय देहि उद्यत्पाद्यम् अन्तवत् देहादि उत्पाद्यम् अन्तवत् मां यजन्तः अध्वरैः युक्ताः प्रजाः धर्मेण रक्षत सन्तन्वन्तः प्रजातन्तून् सुखं दुःखं भवाभवौ प्राप्तं च सेवन्तः मच्चित्ताः विचरिष्यत उदासीनाश्च देहादौ आत्मा रामाः धृतव्रताः मयि आवेश्य मनः सम्यक् माम् अन्ते ब्रह्म यास्यत। श्रीशुकोवाच इति आदिश्य नृपान् कृष्णः भगवान् भुवनेश्वरः तेषां न्ययुङ्क्त पुरुषान् श्रियः मज्जन कर्मणि सपर्याकारयामास सखदेवेन भारत। नरदेवः उचितैः वस्त्रैः भूषणैः स्रग्विलेपनैः भोजयित्वा वर अन्नेन सुस्नातान् सम् अलङ्कृतान् भोगैश्च विविधैः युक्तान् ताम्बूलाद्यैः नृप उचितैः ते पूजिताः मुकुन्देन राजानः मृष्टकुण्डलाः विरेजुः मोचिताः क्लेशात् प्रावुरुड् अन्त यथा ग्रहाः रथान् सद् अश्वान् आरोप्य मणिकाञ्चनभूषितान् प्रीणय्य सुनृतैः वाक्यैः स्वदेशान् प्रति अपाययत्। ते एवं मोचिताः कृष्णात् कृष्णेन सुमहात्मना यैः तमेव ध्यायन्तः कृतानि च जगत्पतेः जगदुः प्रकृतिभ्यस्ते महापुरुषचेष्टितं यदा अन्वशासद भगवान् तथा चक्रुः अतन्त्रिताः जरासन्धं घातयित्वा भीमसेनेन केशवः पार्थाभ्यां संयुतः प्रायात् सखदेवेन पूजितः गत्वा ते काण्डवप्रस्थं शङ्कान् दद्मुः जित अरयः हर्षयन्तः स्वसुहृदः दुर्हृदां च असुकावहाः तच्छ्रुत्वा प्रीतमनसः इन्द्रप्रस्थनिवासिनः मेनिरेमागतं शान्तं राजा च आप्तमनोरथः अभिवन्द्यात् राजानं भीमार्जुन जनार्दनाः सर्वम् आश्रावयं चक्रुः आत्मना यद् अनुष्ठितं निशम्य धर्मराजः तत् केशवेन अनुकम्पितम् आनन्द अश्रुकलां मुञ्चन् प्रेम्णा न उवाच किञ्चन। इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे कृष्णाद्यागमने 370तमोऽध्यायः। श्रीहरये नमः। अतः 470तमोऽध्यायः। श्रीशुकोवाच एवं युधिष्ठिरः राजा जरासन्धवधं विभोः कृष्णस्य च अनुभावं तं श्रुत्वा प्रीतः तम् अब्रवीत्। युधिष्ठिर उवाच ये स्युः त्रैलोक्यगुरवः सर्वे लोकमहेश्वराः वहन्ति दुर्लभं लब्ध्वा शिरसा एव अनुशासनं स भवान् अरविन्दाक्षः दीनानां ईशमानिनां दत्ते अनुशासनं भूमन् तद् अत्यन्तविडम्बनं न हि एकस्य अद्वितीयस्य ब्रह्मणः परमात्मनः कर्मभिः वर्धते तेजः ह्रसते च यथा रवेः न वै ते अजितः भक्तानां मम अहम् इति माधव त्वं तव इति च नानादीः पशूनामिव वैकृता। श्रीशुकोवाच इत्युक्त्वा यज्ञे काले वव्रे युक्तान् स ऋत्विजः कृष्ण अनुमोदितः पार्थः ब्राह्मणान् ब्रह्मवादिनः द्वैपायनः भरद्वाजः सुमन्तुः गौतमो असितः वशिष्ठः चेवनः कण्वः मैत्रेयः कवशः त्रितः विश्वामित्रः वामदेवः सुमतिः जैमिनिः क्रतुः पैलः पराशरः गर्गः वैशम्पायन एव च अथर्वः कश्यपः दौम्यः रामः भार्गव आसुरिः वीतिहोत्रः मधुच्छन्दा वीरसेनः अकृतवर्णः उपहूताः तथा च अन्ये द्रोण भीष्म कृपादयः धृतराष्ट्रः सखसुतः विदुरश्च महामतिः ब्राह्मणा क्षत्रिय वैश्याः शूद्रा यज्ञविदृच्छवः तत्र ईयुः सर्वराजानः राज्ञां प्रकृतयः नृप।
ततस्ते देव यजनं ब्राह्मणाः स्वर्णलाङ्गलैः कृष्ट्वा तत्र यथा आम्नायं दीक्षयान् चक्रिरे नृपं हैमाः किल उपकरणाः वरुणस्य यथा पुरा इन्द्रादयः लोकपालाः विरिञ्चि भव संयुताः स गणाः सिद्धगन्धर्वाः विद्याधरमहोरगाः मुनयः च रक्षांसि खग किन्नरचारणाः राजानश्च समाहूताः राजपत्न्यश्च सर्वशः राजसूयं समीयुः स्म राज्ञः पाण्डुसुतस्य वै मेनिरे कृष्णभक्तस्य सु उपपन्नम् अविस्मिताः आयाजयन् महाराजं याजकाः देववर्चसः राजसूयेन विधिवत् प्राचेतसम् इव अमराः सौते अग्नि अवनीपालः याजकान् सदसस्पतीन् अपूजयन् महाभागान् यथावत्सु समाहितः सदस्य अग्रय अर्हं वै विमृशन्तः सभासदः न अद्य गच्छन् अन्येकान्त्यत्यात् सह देवः तथा अब्रवीत् अर्हति हि अच्युतः श्रैष्ठ्यं भगवान् सात्वतांपतिः एष वै देवताः सर्वाः देशकालधनादयः तदात्मकम् इदं विश्वं क्रतवश्च यदात्मिकम् इदं विश्वं क्रतवश्च यदात्मकाः अग्निः आहुतयः मन्त्राः सांख्यं योगश्च यत्परः एक एव अद्वितीयः असौ एतद् आत्म्यम् इदं जगत् आत्मना आत्माश्रयः सभ्याः सृजति अवति हन्ति अजः विविधानि इह कर्माणि जनयन् यद् अवेक्षया ईहते यद् अयं सर्वश्रेयः धर्मादिलक्षणं तस्मात् कृष्णाय महते दीयतां परमार्हणम् एवं चेत् सर्वभूतानाम् आत्मनश्च अर्हणं भवेत् सर्वभूतात्मभूताय कृष्णाय अनन्य च दर्शिने देयं शान्ताय पूर्णाय दत्तस्य आनन्त्यम् इच्छता इत्युक्त्वा सः देवः अभूत् तूष्णीं कृष्ण अनुभाववित् तच्छ्रुत्वा तुष्टुवुः सर्वे साधु साधु इति सत्तमाः श्रुत्वा द्विज ईरितं राजा ज्ञात्वा हार्दं सभासदां सम् अर्हयत् हृषीकेशं प्रीतः प्रणयविह्वलः तत्पादौ अमनिज्य आपः शिरसा लोकपावनैः स भार्यः स अनुज अमात्यः स कुटुम्बः अवहन्मुदा वासोभिः पीतकौशेयैः भूषणैश्च महाधनैः अर्हयित्वा अश्रुपूर्ण अक्षः न अशकत् सम् अपेक्षितुं युक्तं स भाजितं वीक्ष्य सर्वे प्राञ्जलयः जनाः नमोजयेति नेमुः तं निपेतुः पुष्पवृष्टयः इत्थं निशम्य दमघोषसुतः स्वपीठात् उत्थाय कृष्णगुणवर्णनजातमन्युः उत्क्षिप्य बाहुमिदमाह सदसि अमर्षि संश्रावयन् भगवते परुषाणि अभीतः ईशः दुरत्ययः कालः इति सत्यवती श्रुतिः वृद्धानाम् अपि यद् बुद्धिः बालवाक्यैः विविद्यते यूयं पात्रविदां श्रेष्ठाः मां मन्द्वं बालभाषितं सदसस्पतयः सर्वे कृष्णः यत् सम्मतः अर्हणे तपो विद्याव्रतधरान् ज्ञानविद्वस्तकल्मषान् परमऋषीन् ब्रह्मनिष्ठान् लोकपालैश्च पूजितान् सदस्पतीन् अधिक्रम्य गोपालैः कुलपांसनः यथा काकः पुरोडाशं सपर्यां कथमर्हति वर्णाश्रमकुल अपेतः सर्वधर्म बहिष्कृतः स्वैरवर्ती गुणैः हीनः सपर्यां कथमर्हति ययाति हि न येषां हि कुलं शप्तं सद्भिः बहिष्कृतं वृथा पानरतं शश्वत सपर्यां कथमर्हति ब्रह्मर्षिसेवितान् देशान् हित्वा एते अब्रह्मवर्चसं समुद्रं दुर्गमाश्रित्य बाधन्ते दस्यवः प्रजाः एवमादीनि अभद्राणि बभाषे नष्टमङ्गलः न उवाच किञ्चित् भगवान् यथा सिंहः शिवारुथं भगवत् निन्दनं श्रुत्वा दुस्सहं तत्सभासदः कर्णौ पिधाय निर्जग्मुः शपन्तः चेदिपं रुषा निन्दां भगवतः शृण्वन् तत्परस्य जनस्य वा ततो न अपैति यः सः अपि याति अधः सुकृताच्युतः ततः पाण्डुसुताः क्रुद्धाः मत्स्य कैकेयसृञ्जयाः उद आयुधाः समुत्तस्तुः शिशुपाल जिगांसवः ततः चैद्यः तु असम्भ्रान्तः जगृहे खड्गचर्मणि वत्सयन् कृष्णपक्षीयान् राज्ञः सदसि भारत तावदुत्थाय भगवान् स्वान् निवार्य स्वयं वृषा शिरः क्षुरान्तचक्रेण जहास आपततः रिपोः
शब्दः कोलाहलः अपि आसीत्। शिशुपाले हते महान् तस्य अनुयायिनः भूपाः दुद्रुवुः जीवित ऐशिनः चेद्य देह उत्थितं ज्योतिः वासुदेवम् उपाविशत्। पश्यतां सर्वभूतानाम् उल्का इव भुवि काच्युता जन्मत्रय अनुगुणित वैर संरब्धया दिया ध्यायन् तन्मयतां यातः भावः हि भवकारणं ऋत्विग्भ्यः सदस्येभ्यः दक्षिणां विपुलाम् अदात् सर्वान् सम्पूज्य विधिवत् चक्रे अवभृतम् एकराट् साधयित्वा क्रतुं राज्ञः कृष्णः योगेश्वरेश्वरः उवास कतिचित् मासान् सुहृद्भिः अभियाचितः। ततो अनुज्ञाप्य राजानम् अनिच्छन्तम् अपि ईश्वरः ययौ सभार्यः स अमात्यः स्वपुरं देवकीसुतः वर्णितं तदुपाख्यानं मया ते बहुविस्तरं वैकुण्ठवासिनः जन्म विप्रशापात् पुनः राजसूय अवभृत्येन स्नातः राजा युधिष्ठिरः ब्रह्मक्षत्रसभामध्ये शुशुभे सुरराठिव राज्ञा सभाजिताः सर्वे सुरमानवकेचराः कृष्णं क्रतुं स संशन्तः स्वधामनि ययुः मुदा दुर्योधनं ऋते पापं कलिं कुरुकुल आमयं यः न सेहे श्रियं स्वीतां दृष्ट्वा पाण्डुसुतस्य तां य इदं कीर्तयेद् विष्णोः कर्म चैद्यवदादिकं राजमोक्षं विधानं च सर्वपापैः प्रमुच्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे शिशुपालवधो नाम 400तमोऽध्यायः। श्रीहरये नमः। अथ पञ्चसप्ततमोऽध्यायः। राजोवाच अजातशत्रोः तं दृष्ट्वा राजसूयमहोदयं सर्वे मुमुदिरे ब्रह्मन् नृदेवाः ये समागताः दुर्योधनं वर्जयित्वा राजानः स ऋषयः सुराः इति श्रुतं नः भगवन् तत्र कारणमुच्यतां। ऋषिरुवाच पितामहस्य ते यज्ञे राजसूये महात्मनः बान्धवाः परिचर्यायां तस्य आसन् प्रेमबन्धनाः। भीमः महानस अध्यक्षः धनाध्यक्षः सुयोधनः सहदेवः तु पूजायां नकुलः द्रव्यसाधने गुरुशुश्रूषणे जिष्णुः कृष्णः पाद अवनेजने परिवेशेन द्रुपदजा कर्णः दाने महामनाः युयुधानः विकर्णश्च हार्दिक्यः विदुरादयः बाह्लीकपुत्रा भूर्याद्याः ये च सन्तर्दनादयः निरूपिता महायज्ञे नानाकर्मसु ते तदा प्रवर्तन्ते स्म राजेन्द्र राज्ञः प्रियचिकेशवः ऋत्विक्सदस्य बहुवित्सु सुहृत्तमेषु सुइष्टेषु सुनृतसमर्कणदक्षिणाभिः चैद्ये च चात्वतपतेः चरणं प्रविष्टे चक्रुः ततस्तु अवभृतस्नपनं द्युनद्यां मृदङ्गशङ्खपणवदुन्दुरि आनकगोमुखाः वादित्राणि विचित्राणि नेदुः आवभृतोत्सवे नर्तक्यः नृतो हृष्टाः गायकाः यूतशः जगुः वीणा वेणुतलेन अन्नादः तेषां स दिवम् अस्पृशत् चित्रध्वज पताका अग्रैः इब इन्द्र स्यन्दन आर्वभिः स्व अलङ्कृतैः भटैः भूपाः निर्ययु रुक्ममालिनः यदु सृञ्जय काम्बोज कुरु केकय कौसलाः कम्पयन्तः भुवं सैन्यैः यजमानपुरसराः सदस्य ऋत्विग्द्विज श्रेष्ठाः ब्रह्मघोषेण भूयसा देवर्षिपितृगन्धर्वाः तुष्टुभुः पुष्पवर्षिणः सुअलङ्कृता नराः नार्यः सुगन्धस्रग्भूषण अम्बरैः विलिम्पन्त्यः अभिषिञ्चन्त्यः बीजगृः विविधैः रसैः तैलघोरस गन्धोद हरिद्रा सान्द्रकुङ्कुमैः पुंभिः लिप्ताः प्रलिम्पन्त्यः विजगृः वारयोषितः गुप्तानृभिः निरगमत् उपलब्धम् एतत् देव्यः यथा दिवि विमानवरैः नृदेव्यः ताः मातुलेयसखिभिः परिशिच्यमानाः सव्रीडः सविकसद्वदनाः विरेजुः ताः
देवरान् उत सखीन् शिशिशुः धृतिभिः क्लिन्न अम्बराः विवृत्तगात्रकुच उरुमध्यमामद्याः औत्सुख्यमुक्तकबरात् च्यवमानमाल्याः क्षोभं ददुः मलदियां रुचिरैः विहारैः स सम्राट्रतमारूढः सद् अश्वं रुक्ममालिनं व्यरोचत स्वपत्नीभिः क्रियाभिः कृतुराडिव पत्नी संयाज अवभृत्यैः चरित्वा ते तं ऋत्विजः आचान्तं स्नापयां चक्रुः गङ्गायां सह कृष्णया देवदुन्दुभयोः नेदुः नरदुन्दुभिः समं मुमुचुः पुष्पवर्षाणि देवश्री पितृमानवाः सस्नुः तत्र ततः सर्वे वर्णाश्रमयुता नराः महापातकी अपि यतः सद्यः मुच्येत किल्बिषात् अद्य राजा अगते क्षौमे परिदाय सुअलङ्कृतः ऋत्विक् सदस्य विप्रादीन् आनर्च आभरण अम्बरैः बन्धुज्ञाति नृपान् मित्र सुहृदः अन्यांश सर्वशः अभीक्ष्णं पूजयामास नारायणपरो नृपः सर्वे जनाः सूरुरुचः मणिकुण्डलस्रक् उष्णीष कंचुक दुकूलमहार्घ्यहाराः नार्यश्च कुण्डलयुग अलकवृन्दजुष्ट वक्त्रश्रियः कनकमेखलया विरेजुः अथ ऋत्विजः महाशीलाः सदस्याः ब्रह्मवादिनः ब्रह्मक्षत्रियविट्शूद्राः राजानः ये समागताः देवश्रीपितृभूतानि लोकपालाः सह अनुगाः पूजिताः तम् अनुज्ञाप्य स्वधामनि ययुः नृप हरिदासस्य राजर्षेः राजसूयमहोदयं नैव अतृप्यन् प्रशंसन्तः पिबन् मर्त्यः अमृतं यथा ततो युधिष्ठिरः राजा सुहृत्सम्बन्धि बान्धवान् प्रेम्णा निवासयामास कृष्णं च त्यागकातरः भगवानपि तत्र अङ्गन्यवासीत् तत्प्रियङ्करः प्रस्थाप्य यदुवीरांश्च साम्बादींश्च कुशस्थलीम् इत्थं राजा धर्मसुतः मनोरथ महार्णवं सुदुस्तरं समुत्तीर्य कृष्णेन आसीत् गतज्वरः एकदा अन्तःपुरे तस्य वीक्ष्य दुर्योधनः श्रियम् अतप्यद्राजसूयस्य महित्वं च अच्युतात्मनः यस्मिन् नरेन्द्र दितिजेन्द्र सुरेन्द्र लक्ष्मीः नाना विभान्ति किल विश्वसृज उपकृप्ताः ताभिः पतीन् द्रुपदराजसुता उपतस्ते यस्यां विषक्तहृदयः कुरुराड् अतप्यत् यस्मिन् तदा मधुपतेः महिषी सहस्रं क्षोणीभरेण शनकैः क्वणत् अङ्घ्रिशोभं मध्ये सुचारुकुचकुङ्कुमशोणहारं श्रीमन्मुखं प्रचलकुण्डलकुन्तलाढ्यं सभायां मयक्लृप्तायां क्वापि धर्मसुतो अधिराट् वृतः अनुजैः बन्धुभिश्च कृष्णेन अपि स्वचक्षुषा आसीनः काञ्चने साक्षाद् आसने भगवानिव पारमेष्ट्य श्रियाजुष्टः स्तूयमानश्च वन्दिभिः तत्र दुर्योधनः मानी परीतः भ्रातृभिः नृप किरीटमाली नविशद असि हस्तः क्षिपन् रुषा स्थले अभ्यगृणत् वस्त्रान्तं जलं मत्वा स्थले अपतत् जले च स्थलवत् भ्रान्त्या माया विमोहितः जहास भीमः तं दृष्ट्वा स्त्रियः नृपतयः अपरे निवार्यमाणाः अपि अङ्गराज्ञा कृष्ण अनुमोदिताः सव्रीडतः वाक्वदनः रुषाज्वलन् निष्क्रम्य तूष्णीं प्रययौ गजाक्वयं हा हा इति शब्दः सुमहानभूतसताम् अजातशत्रुः विमना इव अभवत् बभूव तूष्णीं भगवान् भवः भरं समुज्जिहीर्षुः भ्रमति स्म यदृशाम् एतत्ते अभिहितं राजन् यत्पृष्टो अहमिति त्वया सुयोधनस्य दौरात्म्यं राजसूये महाक्रतौ इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे दुर्योधनमानभङ्गः नाम पञ्चसप्ततमोऽध्यायः। श्रीहरये नमः। अथ षट्सप्ततितमोऽध्यायः। श्रीशुकोवाच अथ अन्यदपि कृष्णस्य शृणु कर्म अद्भुतं नृप क्रीडानरशरीरस्य यथा सौभपतिः हतः शिशुपालसखः शाल्वः रुक्मिणी उद्वाह आगतः यदुभिः निर्जितः संगे जरासन्धादेः तथा शाल्वः प्रतिज्ञाम् अकरोत् शृण्वतां सर्वभूभुजाम् यादवीं क्ष्मां करिष्ये पौरुषं मम पश्यत इति मूढः प्रतिज्ञाय देवं पशुपतिं प्रभुम् आराधयामास नृप पांसमुष्टिं सकृद् ग्रसन्
संवत्सरान्ते भगवान् आशुतोष उमापतिः वरेण चन्दयामास शाल्वं शरणमागतं देव असुर मनुष्याणां गन्धर्व उरगरक्षसाम् अभेद्यं कामगम्भव्रे स यानं वृष्णिभीषणं तथा इति गिरिशः आदिष्टः मयः परपुरञ्जयः पुरं निर्माय शाल्वाय प्रदात् सौभम् आयस्मयं स लब्ध्वा कामगम्यानं तमोधाम दुरासदं ययौ द्वारवतीं शाल्वः वैरं वृष्णिकृतं स्मरन् निरुद्य सेनया शाल्वः महत्या भरतर्षभ पुरीं बभञ्ज उपवनानि उद्यानानि च सर्वशः स गोपुराणि द्वाराणि प्रासाद अट्टालतोलिकाः विहारान् स विमान अग्रयान् निपेतुः शस्त्रवृष्टयः शिलाद्रुमाश्च अशनयः सर्पाः आसारशर्कराः प्रचण्डचक्रवातः अभूत् रजसा आच्छादिता दिशः इति अर्ध्यमानाः सौभेन कृष्णस्य नगरी वृषं न अभ्यपद्यत शं राजन् त्रिपुरेण यथा मही प्रद्युम्नः भगवान् वीक्ष्य बाध्यमाना निजा प्रजाः मा बैष्ट इति अभ्यदात् वीरः रथारूढः महायशाः सात्यकिश्चारुदेष्णश्च साम्बः अक्रूर सह अनुजः हार्दिक्यः भानुविन्दश्च गदश्च शुकसारणौ अपरे च महेश्वासाः रथयूतपयूतपाः निर्ययुः दंशिताः गुप्ताः रथ इव अश्वपथादिभिः तथा प्राववृते युद्धं शाल्वान् यदुभिः सह यथा असुराणां विबुधैः तुमुलं लोमहर्षणं ताश्च सौभवतेः माया दिव्यास्त्रैः रुक्मिणीसुतः क्षणेन नाशयामास नैशं तम इव उष्णगुः दिव्याद पञ्चविंशत्या स्वर्णपुङ्कैः अयोमुखैः शाल्वस्य ध्वजिनीपालं शरैः सन्नतपर्वभिः शतेन अताडयत् शाल्वम् एकेन अस्य सैनिकान् दशभिः नेत्रोन् वाहनानि त्रिभिः तदद्भुतं महत्कर्म प्रद्युम्नस्य महात्मनः दृष्ट्वा तं पूजयामासुः सर्वे स्वपर सैनिकाः बहुरूप एकरूपं तद् दृश्यते न च दृश्यते मायामयं मयकृतं दुर्विभाव्यं परैः अभूत् क्वचित् भूमौ क्वचित् व्योम्नि गिरिमूर्ध्नि जले क्वचित् अलात् चक्रवद् भ्राम्यत् सौभं तद् दुरवस्थितं यत्र यत्र लक्ष्येथ सौभग सह सैनिकः शाल्वः ततस्ततो अमुञ्चन् शरान् सात्वत युतपाः शरैः अग्नि अर्क संस्पृशैः आशीविष दुरासदैः पीड्यमान पुर अनीकः शाल्वः अमुह्यत् पर ईरितैः शाल्व अनीकप शस्त्र ओगैः वृष्णि वीराः वृष अर्दिताः न तत्यजुरणं स्वं लोक द्वय जिगीषवः शाल्व अमात्यः द्युमान् नाम प्रद्युम्नन् प्राक् प्रपीडितः आसाद्य गदया मौर्वीं व्याहृत्य व्यनदद्बली प्रद्युम्नं गदयाशीष्ण वक्षस्थलम् अरिन्दमम् अपोवाह रणात्सूतः धर्मविद् दारुकात्मजः लब्धसज्ञः मुहूर्तेन काष्णिगी सारथिमब्रवीत् अहो असाधु इदं सूत यद् रणात् मे अपसर्पणं या यदूनां कुले जातः श्रूयते रणविच्युतः विना मत्क्लीबच्चित्तेन सूतेन प्राप्तकिल्बिषात् किं नो वक्ष्ये अभिसङ्गम्य पितरौ रामकेशौ युद्धात् सम्यक् अपक्रान्तः पृष्टः तत्र आत्मनः क्षमं व्यक्तं मे कथयिष्यन्ति हसन्त्यः भ्रातृजामयः क्लैब्यं कथं वीर तव अन्यैः कथ्यतां मृदे सारथिरुवाच धर्मं विजानता आयुष्मन् कृतं एतत् मया विभोसूत कृष्णगतं रक्षेत् रथिनं सारथिं रथि एतद्विदित्वा तु भवान् मया अपोवाहितः रणात् उपसृष्टः परेण इति मूर्छितः गदया हतः इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे शाल्वयुद्धे षट्सप्ततितमोऽध्यायः श्रीहरये नमः। अथ सप्तसप्ततितमोऽध्यायः श्रीशुकोवाच स तु उपस्पृश्य सलिलं दंशितः धृतकार्मुकः नय मां द्युमतः पार्श्वं वीरस्य इति आह सारथिं विदमन्तं स्वसैन्यानि द्युमन्तं रुक्मिणीसुतः प्रतिगत्य विद्यन् नाराचैः अष्टभिः स्मयन् चतुरः वाहान् सूतम् एकेन च अगनत् द्वाभ्यां धनुश्च एकेतुं च शरेण अन्येन वै शिरः गद सात्यकी साम्बाद्याः जग्नुः सौभपतेः बलं पेतुः समुद्रे सौभेयाः सर्वे चञ्चिन्नकन्दराः एवं यदूनां शाल्वानां निघ्नताम् इतरेतरं युद्धं त्रिणवरात्रं तद् अभूत् तुमुलम् उल्बणम् इन्द्रप्रस्थं गतः कृष्णः आहूतः धर्मसूनुना राजसूये अथ निर्वृत्ते शिशुपाले च संस्थिते कुरु वृद्धान् अनुज्ञाप्य मुनींश्च स सुतामृतां
निमित्तानि अतिघोराणि पश्यन् द्वारवतीं ययौ आह च अहम् इह आयातः आर्य मिश्र अभिसङ्गतः राजन्याश्चैद्यपक्षीयाः नूनं हन्युः पुरी मम वीक्ष्य तत्कथनं स्वानां निरूप्य पुररक्षणं सौभं च शाल्वराजं च दारुकं प्राककेशवः रथं प्रापय मे सूत शाल्वस्य अन्तिकम् आशु वै सम्भ्रमः ते न कर्तव्यः मायावी सौभराटयम् इत्युक्तः चोदयामास रथम् आस्थाय दारुकः विशन्तं ददृशुः सर्वे स्वे परे च अरुण अनुजं शाल्वश्च कृष्णमालोक्य हतप्राय बलेश्वरः प्राहरत् कृष्णसूताय शक्तिं भीमरवां मृधे तामापतन्तीं नभसि महा उल्कामिव रंहसा भासयन्तीं दिशशौरिः सायकैः शतदा अचिनत् तं च षोडशभिः विद्वा बाणैः सौभं च केभ्रमत् अविद्यन् शरसन्दोहैः कं सूर्य इव रश्मिभिः शाल्वः शौरिस्तु दोहो सव्यं शार्ङ्गं शार्ङ्गधन्वनः बिभेद न्यपतत् हस्तात् शार्ङ्गम् आसीत् तत् अद्भुतं हाहाकारः महानासीत् भूतानां तत्र पश्यतां विनद्य सौभराट उच्चैः इदमाह जनार्दनं यत्त्वया मूढः नः सख्युः भ्रातुः भार्या कृत ईक्षतां प्रमत्तः स सभामध्ये त्वया व्यापादितः सखा तं त्वाम् अद्य निशितैः बाणैः अपराजितमानिनं नयामि पुनरावृत्तिं यदि तिष्ठेः मम अग्रतः श्रीभगवानुवाच वृतातुं कत्तसे मन्द न पश्यसि अन्तिके अन्तकं पौरुषं दर्शयन्ति स्म शूराः न बहुभाषिणः इत्युक्त्वा भगवान् शाल्वं गदया भीमवेगया तथाडजत्र सम्रब्धः स च कम्पे वमन् असृक् गदायां सन्निवृत्तायां शाल्वस्तु अन्तरदीयत ततो मुहूर्तम् आगत्य पुरुषः शिरसा अच्युतं देवक्या प्रहितः अस्मीति नत्वा प्रागवचोरुदन् कृष्ण कृष्ण महाबाहो पिता मे पितृवत्सल बद्ध्वा अपनीतः शाल्वेन सौनिकेन यदा पशुः निशम्य विप्रियं कृष्णः मानुषीं प्रकृतिं गतः विमनस्कः गृणी स्नेहात् बभाषे प्राकृतः यथा कथं रामम् असम्भ्रान्तं जित्वा अजेयं सुरासुरैः शाल्वेन अल्पीयसा नीतः पिता मे बलवान् विधिः इति ब्रुवाणे गोविन्दे सौभराट् पत्युपस्थितः वसुदेवम् इव आनीय कृष्णं च इदम् उवाच सः एष ते जनिता तातः यदर्थम् इह जीवसि वदिष्ये वीक्षितः ते अमुं ईशश्चेत् पाहि बालिश एवं निर्बत्स्य मायावी खड्गेन आनकदुन्दुभेः उत्कृत्य शिरः आदाय कस्तं सौभं समाविशत् ततो मुहूर्तं प्रकृतौ उपप्लुतः स्वबोधास्ते स्वजन अनुषङ्गतः महानुभावः तद् अबुद्धयत् आसुरीं मायां स शाल्व प्रसृतां मया उदितां तत्र दूतं न पितुः कलेवरं प्रबुद्धः आजौ सम् अपश्यत् अच्युतः स्वाप्नं यथा च अम्बरचारिणं रिपुं सौभस्थम् आलोक्य निहन्तुमुद्यतः एवं वदन्ति राजर्षे ऋषयः केचन अन्विताः यत् स्ववाचः विरुध्येत नूनं ते न स्मरन्ति उत क्व शोकमोहो स्नेहो वा भयं वा ये अज्ञसम्भवाः क्व च अखण्डितविज्ञान ऐश्वर्यस्तु अखण्डितः यत्पादसेवा ऊर्जितया आत्मविद्यया हिन्वन्ति अनादि आत्मविपर्ययग्रहं लभन्ते आत्मीयम् अनन्तम् ऐश्वर्यं कुतो अनुमोहः परमस्य सद्गतेः तं शस्त्रपूगैः प्रहरन्तमोजसा शाल्वं शरैः शौरिः अमोघविक्रमः विद्वा अच्छिनत् वर्म धनुः शिरोमणिं सौभं च शत्रोः गदया रुरोजः तत्कृष्णहस्त ईरितया विचूर्णितं पपाततो ये गदया सहस्रदा विसृज्य तद्भूतलमास्थितः गदाम् उद्यम्य शाल्वः अच्युतम् अभ्यगादृतम् आधावतः स गदं तस्य बाहुं बल्लेन चित्वात रथाङ्गम् अद्भुतं वदाय शाल्वस्य लयार्क सन्निभं बिभ्रत् बभौ स अर्क इव उदयाचलः जगारतेन एव शिरः सकुण्डलं किरीटयुक्तं पुरुमायिनः हरिः वज्रेण वृत्रस्य यदा पुरन्दरः बभूव हा इति वचः तदा नृणां तस्मिन् निपतिते पापे सौभे च गदया हते नेदुगोदुन्दुभयः राजन् दिवि देवगण ईरिताः सखीनाम् अपचितिं कुर्वन् दन्तवक्त्रः रुषा अभ्यगात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे सौभगवतो नाम सप्तसप्ततमोऽध्यायः। श्रीहरये नमः।
अथ अष्टसप्ततितमोऽध्यायः। श्रीशुकोवाच शिशुपालस्य शाल्वस्य पौण्ड्रकस्यापि दुर्मतिः परलोकगतानां च कुर्वन् पारोक्ष्य सौहृदम् एकः पदातिः संक्रुद्धः गदापाणिः प्रकम्पयन् पद्भ्याम् इमां महाराज महासत्त्वः अदृश्यत तं तथा आयान्तम् आलोक्य गदाम् आधाय सत्वरः अवप्लुत्य रथात् कृष्णः सिन्धुं वेला इव प्रत्यदात्। गदामुद्यम्य कारुषः मुकुन्दं प्राह दुर्मदः दिष्ठया भवान् अद्य मम दृष्टिपथं गतः त्वं मातुलेयः नः कृष्ण मित्रदृक् मां जिगांससि अतः त्वां गदया मन्द हनिष्ये वज्रकल्पया तर्हि आनृण्यम् उपैमि अज्ञ मित्राणां मित्रवत्सलः बन्धुरूपम् अरिं हत्वा व्याधिं देहचरं यथा एवं रूक्षैः तुदन् वाक्यैः कृष्णं तोत्रैः इव द्विपं गदया अताडयत् मूर्ध्नि सिंहवत् व्यनदच्च सः। गदया अभिगतः अपि आजौ न चचाल यदुद्वहः कृष्णः अपि तम् अहन्गुर्व्या कौमोदक्यास्तनान्तरे गदा निर्भिन्न हृदयः उद्वमन् रुधिरं मुखात् प्रसार्य केशबाहु अङ्घ्रीन् धरण्यां न्यपतद्यसुः ततः सूक्ष्मतरं ज्योतिः कृष्णम् आविशत् अद्भुतं पश्यतां सर्वभूतानां यथा चैत्यवते नृपः विदूरस्थः तु तद्भ्राता भ्रातृशोकपरिप्लुतः आगच्छत् असि चर्माभ्याम् उच्छ्वसन् तद्जिगांसयां तस्य च आपततः कृष्णः चक्रेण चुरनेमिना शिरोजहार राजेन्द्र स किरीटं स कुण्डलम् एवं सौभं च शाल्वं च दन्तवक्त्रं सह अनुजं हत्वा दुर्विषहान् अन्यैः ईडितः सुरमानवैः मुनिभिः सिद्धगन्धर्वैः विद्याधरमहोरगैः अप्सरोभिः पितृगणैः यक्षैः किन्नरचारणैः उपगीयमानविजयः कुसुमैः अभिवर्षितः वृतश्च वृष्णिप्रवरैः विवेश अलङ्कृतं पुरीम् एवं योगेश्वर कृष्णः भगवान् जगदीश्वरः ईयते पशुदृष्टीनां निर्जितः जयति इति सः श्रुत्वा युद्ध उद्यमं रामः कुरूणां सह पाण्डवैः तीर्थ अभिषेक व्याजेन मध्यस्थः प्राययौ किल स्नात्वा प्रभासे संतर्प्य देवर्षि पितृमानवान् सरस्वतीं प्रतिस्रोतं ययौ ब्राह्मणसंवृतः पृथूदकं बिन्दुसरः त्रितकूपं सुदर्शनं विशालं ब्रह्मतीर्थं च चक्रं प्राचीं सरस्वतीं यमुनाम् अनु यानि एव गङ्गाम् अनु च भारत जगामनैमिषं यत्र ऋषयः सत्रमासते तम् आगतम् अभिप्रेत्य मुनयः दीर्घसत्रिणः अभिनन्द्य यथा न्यायं प्रणम्य उत्थाय च अर्चयन् सः अर्चितः स परिवारः कृत आसन परिग्रहः रोमहर्षणमासीनं महर्षेः शिष्यम् ऐषत अप्रत्युत्थायिनं सूतम् अकृतप्रह्वण अञ्जलिम् अध्यासीनं च तान् विप्रान् चुकोप उद्वीच्य माधवः कस्मात् असौ इमान् विप्रान् अध्यास्ते प्रतिलोमजः धर्मपालान् तथैव आस्मान् वदमर्हति दुर्मतिः ऋषेः भगवतः भूत्वा शिष्यः अधीत्य बहूनि च स इतिहासपुराणानि धर्मशास्त्राणि सर्वशः अदान्तस्य अविनीतस्य वृथापण्डितमानिनः न गुणाय भवन्ति स्म नटस्य इव अजितात्मनः एतदर्थः हि लोके अस्मिन् अवतारः मया कृतः बद्या मे धर्मध्वजिनः ते हि पातकिनः अधिकाः ये तावदुक्त्वा भगवान् निवृत्तः असद्वदादपि भावित्वात् तं कुशाग्रेण करस्तेन अहनत् प्रभुः हा हा इति वादिनः सर्वे मुनयः खिन्नमानसाः ऊचुः संकर्षणं देवम् अधर्मः ते कृतः प्रभो अस्य ब्रह्मासनं दत्तम् अस्माभिः यदुनन्दन आयुश्च आत्म अक्लमं तावत् यावत् सत्रं समाप्यते अजानता एव आचरितः त्वया ब्रह्मवदः यथा योगेश्वरस्य भवतः न आम्नायः अपि नियामकः यदि एतद् ब्रह्महत्यायाः पावनं लोकपावन चरिष्यति भवान् लोकसंग्रहः अनन्यचोदितः श्रीभगवान् उवाच करिष्ये वद निर्वेशं लोक अनुग्रहकाम्यया नियमः प्रथमे कल्पे यावान् तु स तु विधीयतां दीर्घम् आयुः बत एतस्य सत्वम् इन्द्रियमेव च
आशासितं यत्तद् ब्रूत साधय योगमायया ऋषय ऊचुः अस्त्रस्य तव वीर्यस्य मृत्योः अस्माकमेव च यथा भवेद् वचः सत्यं तथा राम विधीयतां श्रीभगवानुवाच आत्मा वै पुत्रः उत्पन्नः इति वेद अनुशासनं तस्मात् अस्य भवेद्वक्ता आयुः इन्द्रिय सत्त्ववान् किं वः कामः मुनिश्रेष्ठाः ब्रूत अहं करवाणि अथ अजानतास्तु अपचितिं यथा मे चिन्त्यतां बुधाः ऋषय ऊचुः इल्वलस्य सुतः घोरः बल्वलः नामदानवः स दूषयन्ति नः सत्रमेत्य पर्वणि तं पापं जहीदाशार्ह तन्न शुश्रूषणं परं भूय शोडित विमूत्र सुरा मांस अभिमरवर्षिणं ततश्च भ्रातरं वर्षं परीत्य सुसमाहितः सरित्वा 12 मासान् तीर्थस्नायि विशुद्ध्यसे इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे बलदेवचरित्रे बल्वल वध उपक्रमः नाम 870तमोऽध्यायः। श्रीहरये नमः। अथ 89तमोऽध्यायः। श्रीशुकोवाच ततः पर्वणि उपावृत्ते प्रचण्डः पांसुवर्षणः भीमः वायुरभूत् राजन् पूय गन्धस्तु सर्वशः ततो अमेद्यम् अयं वर्षं बल्वलेन विनिर्मितम् अभवत् यज्ञशालायां सः अन्वदृश्यत शूलदृक् तं विलोक्य बृहत्कायं भिन्न अञ्जनचय उपमं तप्त ताम्रशिखा श्मश्रुं दंष्ट्र उग्रभृकुटिमुखं सस्मारमुसलं रामः परसैन्यविदारणं हलं च दैत्यदमनं ते तूर्णम् उपतस्ततुः तम् आकृष्य हल अग्रेण बल्बलं गगनेचरं मुसलेन अहनत् क्रुद्धः मूर्धनि ब्रह्मदृहम्बलः सो अपतद्भुवि निर्भिन्न ललाटः असृक् समुत्सृजन् मुञ्चन् आर्तस्वरं शैलः यथा वज्रहतो अरुणः संस्तुत्य मुनयः रामं प्रयुज्य अवितत आशिषः अभ्यषिञ्चन् महाभागाः वृत्रघ्नं विबुधा यथा वैजयन्तीं ददुः मालां श्रीदाम अम्लानपङ्कजां रामाय वाससि दिव्यानि आभरणानि च अथ तैः अभ्यनुज्ञातः कौशिकीं एत्य ब्राह्मणैः स्नात्वा सरोवरमगात् यतः सरयुः आस्रावत् अनुस्रोतेन सरयों प्रयागम् उपगम्य सः स्नात्वा संतर्प्य देवादीन् जगाम पुलकाश्रमं गोमतीं कण्डकीं स्नात्वा विपाशां शोण आप्लुतः गयां गत्वा पितॄन् इष्ट्वा गङ्गासागरं सङ्गमे उपस्पृश्य महेन्द्राद्रौ रामं दृष्ट्वा अभिवाद्य च सप्तगोदावरीं वेणां पंपां भीमरतीं ततः स्कन्दं दृष्ट्वा ययौ रामः श्रीशैलं गिरिशालयं द्रविडेषु महापुण्यं दृष्ट्वा अद्रिं वेङ्कटं प्रभुः कामकोष्णीं पुरीं काञ्चीं कावेरीं च सरिद्वरां श्रीरङ्गाख्यं महापुण्यं यत्र सन्निहितः हरिः ऋषभाद्रिं हरेः क्षेत्रं दक्षिणां मथुरां तथा सामुद्रं सेतुम् अगमत् महापातकनाशनं तत्र आयुधम् अदात् धेनुः ब्राह्मणेभ्यः हलायुधः कृतमालां ताम्रपर्णे मलयं च कुलाचलं तत्र अगस्त्यम् आसीनं नमस्कृत्य अभिवाद्य च योजितः तेन आशीर्भिः अनुज्ञातः गतो अर्णवं दक्षिणं तत्र कन्याख्यां दुर्गां देवीं ददर्श सः ततः फाल्गुनमासाद्य पञ्चाप्सरसम् उत्तमं विष्णुः सन्निहितः यत्र स्नात्वा स्पर्शद् गव अयुतं ततो अभिव्रज्य भगवान् केरलांस्तु त्रिगर्तकान् गोकर्णाख्यं शिवक्षेत्रं सान्निध्यं यत्र दुर्जटेः आर्यां द्वैपायनीं दृष्ट्वा शूर्पारकम् अगात् बलः तापीं पयोष्णीं निर्विद्याम् उपस्पृश्य अथ दण्डकं प्रविश्य रेवाम् अगमत् यत्र माहिष्मतीपुरी मनुतीर्थम् उपस्पृश्य प्रवासं पुनरागमत् श्रुत्वा द्विजैः कथ्यमानं कुरु पाण्डवसंयुगे सर्वराजन्यनिधनं भारं मेने कृतं भुवः स भीम दुर्योधनयोः गदाभ्यां युध्यतोः मृदे वारयिष्यन् विनशनं जगाम यदुनन्दनः युधिष्ठिरस्तु तं दृष्ट्वा यमौ कृष्णार्जुनौ अपि अभिवाद्य अभवन् तूष्णीं किं विवक्षुः इह आगतः
गदापाणि उभौ दृष्ट्वा संरब्धौ विजयैषिणौ मण्डलानि विचित्राणि चरन्तौ इदमब्रवीत् युवां तुल्यबलौ वीरौ हे राजन् हे वृकोदर एकं प्राणादिकं मन्ये उत एकं शिक्षया अधिकं तस्मात् एकतरस्य इह युवयोः समवीर्ययोः न लक्ष्यते जयो अन्यो वा विरमतु अफलः रणः न तद्वाक्यं जग्रहुतुः बद्धवैरौ नृप अर्थवत् अनुस्मरन्तौ अन्योन्यं दुरुक्तं दुष्कृतानि च दिष्टं तद् अनुमन्मानः रामः द्वारवतीं ये उग्रसेनादिभिः प्रीतैः ज्ञातिभिः समुपागतः तं पुनः नैमिषं प्राप्तं ऋषयः अयाचयन् मुदा क्रतु अङ्गं क्रतुभिः सर्वैः निवृत्त अखिल विग्रहं तेभ्यः विशुद्धविज्ञानं भगवान् व्यतरद् विभुः येन एव आत्मनि अधः विश्वम् आत्मानं विश्वगं विदुः स्वपत्न्या अवभृतस्नातः ज्ञातिबन्धु सुहृद्वृतः रेजे स्वज्योत्स्नया एव इन्दुः सुवासः सुष्ठु अलङ्कृतः ईदृग्विधानि असङ्ख्यानि बलस्य बलशालिनः अनन्तस्य अप्रमेयस्य मायामर्त्यस्य सन्ति यो अनुस्मरेत् रामस्य कर्माणि अद्भुतकर्मणः सायं प्रातः अनन्तस्य विष्णोः स दैतः भवेत् इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे बलदेव तीर्थयात्रा निरूपणं नाम 1980तमोऽध्यायः। श्रीहरये नमः। अथ 80तमोऽध्यायः। राजोवाच भगवान् यानि च अन्यानि मुकुन्दस्य महात्मनः वीर्याणि अनन्तवीर्यस्य श्रोतुमिच्छामहे प्रभो को नु श्रुत्वा असकृत् ब्रह्मन् उत्तमश्लोक सत्कथाः विरमेथ विशेषज्ञः विषण्णः काममार्गणैः सावागेया तस्य गुणान् गृणीते करौ च तत्कर्म करौ मनश्च स्मरेत् वसन्तं स्थिरजङ्गमेषु शृणोति तत्पुण्यकथाः स कर्णः शिरस्तु तस्य उभयलिङ्गम् आनमेत् तदेव यत् पश्यति तद्धि चक्षुः अङ्गानि विष्णोः ततज्जनानां पादोदकं यानि भजन्ति नित्यम्। सूत उवाच विष्णुराथेन सम्पृष्टः भगवान् बादरायणिः वासुदेवे भगवती निमग्नहृदयः अब्रवीत्। श्रीशुकोवाच कृष्णस्य आसीत् सखा कश्चित् ब्राह्मणः ब्रह्मवित्तमः विरक्तः इन्द्रिय अर्थेषु प्रशान्त आत्मा जितेन्द्रियः यदृच्या उपपन्नेन वर्तमानः गृहाश्रमे तस्य भार्या कुचैलस्य चुक्षामा च तदाविदा पतिव्रता पतिं प्राह लायता वदनेन सा दरिद्रा सीदमाना सा वेपमाना अभिगम्य च ननु ब्रह्मन् भगवतः सखा साक्षात् श्रियपतिः ब्रह्मण्यश्च शरण्यश्च भगवान् सात्वतर्षभः तम् उपैः महाभागा साधूनां च परायणं दास्यति द्रवणं भूरि सीदते ते कुटुम्बिने आस्ते अधुना द्वारवत्यां भोजविष्णुषु अन्धकेश्वरः स्मरतः पादकमलम् आत्मानम् अपि यच्छति किं नो अर्थकामान् भजतः न अत्यभीष्टां जगद्गुरुः स एवं भार्यया विप्रः बहुशः प्रार्थितः मृदु अयं हि परमो लाभः उत्तमश्लोकदर्शनम् इति संचिन्त्य मनसा गमनाय मतिं ददे अपि अस्ति उपायनं किञ्चित् गृहे कल्याणी दीयतां याचित्वा चतुरः मुष्टीन् विप्रान् पृथुकतण्डुलान् शैलखण्डेन तान् बद्ध्वा भर्त्रे प्रादात् उपायनं स तान् आदाय विप्र अग्रयः प्राययो द्वारकां किल कृष्णसन्दर्शनं मह्यं कथं स्यात् इति चिन्तयन् त्रीणि गुल्मानि अतीयाय तिस्रकक्षाश्च स द्विजः विप्रः अगम्यान् अन्धकवृष्णीनां गृहेषु अच्युतधर्मिणां गृहं द्वयश्च सहस्राणां महिषीणां हरेः द्विज विशेष एकतमं श्रीमत् ब्रह्मानन्दं गतो यथा तं विलोक्य अच्युतः दूरात् प्रिया पर्यङ्कमास्थितः सहसा उत्थाय च अभ्येत्य दोर्भ्यां पर्यगृहीत मुदां सख्युः प्रियस्य विप्रशेः अङ्गसङ्ग अतिनिर्वृतः प्रीतः व्यमुञ्चत् अब्बिन्दून् नेत्राभ्यां पुष्करेक्षणः अथ उपवेश्य पर्यङ्कं स्वयं च सख्युः समर्हणम् उपकृत्य अवनिज्य अस्य पादौ पाद अवनेजनीः अग्रही शिरसा राजन् भगवान् लोकपावनः व्यलिम्पत् दिव्यगन्धेन चन्दन अगरु कुङ्कुमैः
धूपैः सुरभिः मित्रं प्रदीप आवलिभिः मुदा अर्चित्वा आवेद्य ताम्बूलं गां च स्वागतम् अब्रवीत् कुचैलं मलिनं क्षामं द्विजं धमनि सन्ततं देवी पर्यचरत् साक्षात् चामरव्यजनेन वै अन्तःपुरजनः दृष्ट्वा कृष्णेन अमलकीर्तिना विस्मितः अभूत् अतिप्रीत्या अवधूतं सह भाजितं किम् अनेन कृतं पुण्यम् अवधूतेन भिक्षुना श्रियाहीनेन लोके अस्मिन् गर्हितेन अधमेन च यो असौ त्रिलोकगुरुणा श्रीनिवासेन संवृतः पर्यङ्कस्तां श्रियं हित्वा परिष्वक्तः अग्रजः यथा कथयाञ्चक्रतुः गाताः पूर्वाः गुरुकुले सतोः आत्मनोः ललिताः राजन् करौ गृह्य परस्परं श्रीभगवानुवाच अभिब्रह्मन् गुरुकुलात् भवता लब्धदक्षिणात् समावृत्तेन धर्मज्ञा भार्या ऊटा सदृशी न वा प्रायः गृहेषु ते चित्तम् अकाम विगतं तथा न एव अतिप्रियसे विद्वन् धनेषु विदितं हि मे केचित् कुर्वन्ति कर्माणि कामैः अगतचेतसः त्यजन्तः प्रकृतिः दैवीः यथा अहं लोकसङ्ग्रहं कच्चित् गुरुकुले वासं ब्रह्मन् स्मरसि नौ यतः द्विजः विज्ञाय विज्ञेयं तमसः पारम् अश्नुते स वै सत्कर्मणां साक्षात् द्विजातेः इह सम्भवः आद्यः अङ्ग यत्र आश्रमिणां यथा अहं ज्ञानदः गुरुः ननु अर्थकोविदाः ब्रह्मन् वर्णाश्रमवतां इह ये मया गुरुणा वाचा तरन्ति अञ्जः भवार्णवं न अहं युज्या प्रजादिभ्यां तपसा उपशमेन वा तुष्येयं सर्वभूतात्मा गुरुशुश्रूषया यथा अपीनः स्मर्यते ब्रह्मन् वृत्तं निवसतां गुरौ गुरुदारैः चोदितानां इन्धन आनयने क्वचित् प्रविष्टानां महारण्यम् अपहृतौ सुमहद्विजो वातवर्षम् अभूत् तीव्रं निष्ठुराः स्तनयित्नवः सूर्यश्च अस्तं गतः तावत् तमसा च आवृता दिशः निम्नं कूलं जलमयं न प्राज्ञायत किञ्चन वयं वृषं तत्र महानिलाम्बुभिः निहन्यमानाः मुहुः अम्बुसम्प्लवे दिशो अविदन्तः अथ परस्परं वने गृहीतः स्ताः परिबभ्रिम आतुराः एतद्विदित्वा उदिते रवौ सान्दीपनिः गुरुः अन्वेषमाणः नः शिष्यान् आचार्यः अपश्यत् आतुरान् अहो हे पुत्रकाः यूयम् अस्मदर्थे अतिदुःखिताः आत्मा वै प्राणिना प्रेष्ठः तम् अनादृत्य मत्पराः एव हि सत्शिष्यैः कर्तव्यं गुरुनिष्कृतं यद्वै विशुद्धभावेन सर्वार्थ आत्मार्पणं गुरौ तुष्टोऽहं भोः द्विजश्रेष्ठाः सत्याः सन्तु मनोरथाः छन्दांसि अयातयामानि भवन्तु इह परत्र च इत्थं विधानि अनेकानि वसतां गुरुवेश्मसु गुरोः अनुग्रहेण एव पुमान् पूर्णः प्रशान्तये ब्राह्मण उवाच किम् अस्माभिः अनिर्वृत्तं देवदेव जगद्गुरो भवता सत्यकामेन येषां वासः गुरौ अभूत् यः यत् छन्दोमयं ब्रह्मदेहः आवपनं विभो श्रेयसां तस्य गुरुषु वासः अत्यन्तविडम्बनम् इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां दशमस्कन्धे उत्तरार्धे श्रीदामचरिते 80तमोऽध्यायः। श्रीहरये नमः।